अथ ऋग्वेदस्य पञ्चमे मण्डले चतुर्थाष्टके द्वितीयोऽध्यायः अथ तृतीयोऽनुवाकः त्रयस्त्रिंशम् सूक्तम् दशर्थस्यास्य सूक्तस्य प्राजापत्यः संवरणऋषिः इन्द्रो देवता त्रिष्टुप् छन्दः हरिः महि महे तवसे दीध्ये नृनिन्द्रायेत्थ तवसे अतव्यान् यो अस्मै सुमतिं वाजसातौ स्तुतो जने समर्यश्चिकेत स त्वं न इन्द्रो धियसा नो अर्कैर्हरीणां वृषण्योक्त्रमश्रेः या इत्था मघवन्ननुजोषं वक्षो अभि प्रार्यः सक्षीजनान् न ते त इन्द्राभ्यस्मदृश्वा युक्तासो अब्रह्मता यदसन् तिष्ठारथमधीतं वज्रहस्तारश्मिं देवायमसेष्वश्वः पुरुयत्त इन्द्रसन्त्युक्था गवे चकर्थोर्वरासु युध्यन् ततक्षे सूर्याय चिदोकसि स्वेभृशा समत्सु दासस्य नामचित् वयं ते त इन्द्रये च नरः शर्धो जज्ञानायातश्च रथाः अस्माञ्जगम्यादहि सुष्मसत्त्वा भगो न हव्यः प्रभृतेषु चारुः पपृक्षण्यमिन्द्रत्वेयो यो नृम्णानि च नृतमानोऽमर्तः स न एनीं वसवानो रयिं दाः प्रार्यः स्तुषे तु विमघस्य दानम् एवान इन्द्रोऽतिभिरव पाहि गृणतः शूरकारून् उत त्वचं ददतो वाजसातौ पिप्रीहि मध्वः सुसुतस्य चारोः उतत्येमा पौरुकुत्स्यस्य शूरेऽस्त्रसदस्योर् हिरणिनोरराणाः वहन्तु मा दशास्येताशोऽस्य गौरीक्षितस्य क्रतुभिर्नु सश्चे उतत्ये मा मारुताश्वस्य शोणाः क्रत्वा मघासो विदथस्य रातौ सहस्रामेच्यवतानो ददान आनूकमर्यो वपुषेनार्चत् उतत्येमा ध्वन्यस्य जुष्टा लक्ष्मण्यस्य सुरुचो यतानाः मह्नारायः संवरणस्य ऋषेर्ब्रजं न गावः प्रयता अपिग्मन् चतुस्त्रिंशं सूक्तं नवर्चस्यास्य सूक्तस्य प्राजापत्यः संवरणऋषिः इन्द्रो देवता प्रथमाद्यष्टर्चां जगति नवम्याश्च त्रिष्टुप् छन्दसि ॐ अजातशत्रुमजरास्वर्वत्यनु स्वधामितादस्ममीयते सुनोतनापचत ब्रह्मवाहसे पुरुष्टुप्
तुताय प्रतरं दधातना आयः सोमेन जठरामपि प्रतामन्दत मघवामध्वो अन्धसः यदि मृगाय हन्तवे महाबधः सहस्रभृष्टिमुशनाबधं यमत् यो अस्मै धंस उत वाय ऊधनि सोमं सुनोति भवति द्युमाम् अह अपापशक्रस्ततनुष्टिमूहति तनूशुभ्रं मघवाय कवासखः यस्यावधीत् पितरं यस्य मातरं यस्य शक्रो भ्रातरं नात ईशते वेतीद्वस्य प्रयतायतं करो न किल्विषादीशते वस्व आकरः न पञ्चभिर्दशभिर्वष्टजारभं नाशुन्वता सचते पुष्यता च न जिनाति वेदमुया हन्ति वा धुनिरा देवयुं भजति गोमति ब्रजे वित्वक्षणः समृतौ चक्रमासजो सुन्वतो विषुणः सुन्वतो वृधः इन्द्रो विश्वस्य दमिता विभीषणो यथावशं नयति दासमार्यः समीं पणे रजति भोजनं मुषे विदाशुषे भजति सूनरं वसु दुर्गे च न ध्रियते विश्व आपुरु जनो यो अस्यातभिषीमचुक्रुधत् संयञ्जनौ सुधनौ विश्वशर्धसा भवेदिन्द्रो मघवागोषु शुभ्रिषु युजं ह्यन्यमकृता प्रवेपन्युदीं गव्यं सृजते सत्त्वभिर्धुनिः सहस्रसामाग्निवेशिं गृणीषे शत्रिमग्न उपमां केतुमर्यः तस्मा आपः संयतः पीपयन्त तस्मिन्क्षत्र मम बत्वेशमस्तु पञ्चत्रिंशं सूक्तम् अष्टर्चस्यास्य सूक्तस्याङ्गिरसः प्रभूवसुर्ऋषिः इन्द्रो देवता प्रथमादिसप्तर्चा मनुष्टुप् अष्टम्याश्च पङ्क्तिश्छन्दसि ॐ यस्ते साधिष्ठो वस इन्द्राक्रतुष्टमाभर अस्मभ्यं चरिषणी सहं सष्णिं भाजे सुदुष्टरम् यदिन्द्रते चतस्रो यच्छूरसन्ति तिस्रः यद्वा पञ्चक्षितीनामवस्तस्तु न आभर आते वो वरेण्यं बृषन्तमस्य हूमहे बृषजूतिर्ह जज्ञिष आभूभिरिन्द्रतुर्बणिः बृषाह्यस्य राधसे जज्ञिषे वृष्णिते शवः स्वक्षत्रं ते धृषन्मनः सत्राहमिन्द्रपौंस्यम् त्वं तमिन्द्रमर्त्यममित्रयन्तमद्रिवः सर्वरथा शतक्रतो नीयाहि शवसस्पते त्वामिद्वृत्रहन्तमा जनासो वृक्तबर्हिषः उग्रं पूर्वीषु पूर्व्यं हवन्ते वाजसातये अस्माकमिन्द्रदुष्टरं पुरो यावानमाजिषु स यावानं धने धने
भाजयन्तमवारथम् अस्माकमिन्द्रे हि नो रथमवापुरं ध्या वयं सविष्ठवार्यं दिवि श्रवो दधीमहि दिवि स्तोमं मनामहे षट्त्रिंशं सूक्तं षडर्चस्यास्य सूक्तस्याङ्गिरसः प्रभुवसूर्ऋषिः इन्द्रो देवता प्रथमा द्वितीययोर्ऋचो चतुर्थ्यादितृचस्य च त्रिष्टुप् तृतीयायाश्च जगति छन्दसि ॐ स आगमदिन्द्रो यो वसूनां चिकेतद्धातुं दामनोरयीणाम् धन्वचरो नाभंसगस्त्रिषाणश्चकमानः पिबतु दुग्धमंशुम् आते हनु हरिवः शूरशिप्रे रुहत्सोमो न पर्वतस्य पृष्ठे अनुत्वा राजन्नर्बतो न हिन्वन्गीर्भिर्मदेम पुरुहूत विश्वे चक्रं न वृत्तं पुरुहूत वेपते मनोभियामे अमतेरिदद्रिवः रथादधित्वा जरिता सदा वृध कुविन्नुस्तोषन्मघवन् पुरुवसुः एष ग्रामेव जरिता त इन्द्रेयर्ति वाचं बृहदाशुषाणः प्रासव्येन मघवन्यं शिरायः प्रदक्षिणिद्धरिवो मा विवेनः वृषात्वा वृषणं वर्धतु द्यौर्वृषा वृषभ्यां वहसे हरिभ्यां स नो वृषा वृषरथः सुशिप्र वृषक्रतो वृषा वज्रिन्भरेधाः यो रोहितौ वाजिनौ वाजिनी वान्त्रिभिः शतैः स च मानावदिष्ट यूने समस्मै क्षितयो नवन्दाम् श्रुतरथाय मरुतो दुवो या सप्तत्रिंशं सूक्तम् पञ्चर्चस्यास्य सूक्तस्य भौमोत्रिर्ऋषिः इन्द्रो देवता त्रिष्टुप् छन्दः ॐ सम्भानुनायतते सूर्यस्याजुह्वानो घृतपृष्ठः स्वञ्चाः तस्मा अमृध्रा उषशो विच्छान्य इन्द्राय सुनवामेत्याह समिद्धाग्निर्वनवत्स्तीर्णबर्हिर्युक्तग्राव सुतसोमो जराते ग्रावाणो यस्ये शिरं वदन्त्ययदध्वर्युर्हविषावसिन्धुम् बधूरियं पतिमिच्छन्त्येति य ईं वहाते महिषीमिशिराम् आस्य श्रवस्याद्रथ आच घोषात्पुरु सहस्रा परिवर्तयाते न स राजा व्यथते यस्मिन्निन्द्रस्तीव्रं सोमम् पिबति गोसखायम् आसत्वनैरजति हन्ति वृत्रं क्षेति क्षितिः सुभगो नाम पुष्यन् पुष्यात्क्षेमे अभियोगे भवात्युभे वृतौ संयति संजयादि प्रियः सूर्ये प्रियो अग्ना भवादि य इन्द्राय सुतसोमो ददाशत् अष्टात्रिंशं सूक्तम्
पञ्चर्थस्यास्य सूक्तस्य भौमोत्तिर्ऋषिः इन्द्रो देवता अनुष्टुप् छन्दः ॐ उरोष्ट इन्द्र राधसो बिभ्वीरातिः शतक्रतो अधानो विश्वचर्षणे द्युम्ना सुक्षत्रमं हय यदीमिन्द्रश्रवाय्यमिषम् सविष्ठ दधिषे पप्रथे दीर्घश्रुत्तमम् हिरण्यवर्ण दुष्टरम् सुष्मासो येते अद्रिवो मेहना केतसापः उभा देवाभिष्ठये दिवश्चाग्मश्च राजथः उतो नो अस्य कस्याचिद्दक्षस्य तवावृत्रहन् अस्मभ्यं नृम्णमाभरास्मभ्यं नृमणस्य से नूता आभिरभिष्टिभिस्तव शर्मञ्छतक्रतो इन्द्रस्यामसु गोपाः शूरस्यामसु गोपाः एकोनचत्वारिंशं सूक्तम् पञ्चर्थस्यास्य सूक्तस्य भौमोत्तिर्ऋषिः इन्द्रो देवता प्रथमादिचतुर्ऋचामनुष्टुप् पञ्चम्याश्च पङ्क्तिश्छन्दसि ॐ यदिन्द्रचित्रमेहनास्ति त्वादातमद्रिवः राधस्तन्नो विदद्वस उभया हस्त्याभर यन्मन्यसे वरेण्यमिन्द्र द्युक्षं तदाभर विद्यामतस्य ते वयमकूपारस्य दावने यत्ते दित्सु प्राराध्यं मनो अस्ति श्रुतं बृहत् तेन दृढः चिदद्रिव आवाजं दर्शिसातये मम हिष्ठं वो मघोनां राजानं चर्षणीनाम् इन्द्रामुपप्रशस्तये पूर्वीभिर्जुजुषे गिरः अस्मा इत्काव्यं वच उक्थमिन्द्राय शंस्यम् तस्मा उ ब्रह्मवाहसे गिरो वर्धन्त्यत्र यो गिरः शुम्भन्त्यत्र यः चत्वारिंशं सूक्तम् न वर्चस्यास्य सूक्तस्य भौमोत्तिर्ऋषिः प्रथमादिचतुर्ऋचामिन्द्रः पञ्चम्याः सूर्यः षष्ठ्यादिचतश्रीणां चात्रिर्देवता प्रथमादित्रिचस्योऽश्णिक् चतुर्थ्याः षष्ठ्यादित्रिचस्य च त्रिष्टुप् पञ्चमी नवम्योश्चानुष्टुप् छन्दांसि ॐ आयाह्यद्रिभिः सुतं सोमं सोमपतेऽपिव वृषन्निन्द्रवृषभिर्वृत्रहन्तम् वृषाग्रावा वृषामदो वृषा सोमो अयं सुतः वृषन्निन्द्र वृषभिर्वृत्रहन्तम् वृषात्वा वृषणं हुवे वज्रिञ्चित्राभिरूतिभिः वृषन्निन्द्र वृषभिर्वृत्रहन्तम् ऋजीषी वज्री वृषभस्तुराषाक्षुष्मी राजा वृत्रः सोमपावा युक्त्वा हरिभ्यामुपयासदर्वान् माध्यन्दिने सवने मत्सदिन्द्रः
यत्वा सूर्या स्वर्भानुस्तमसा विद्यदासुरः अक्षेत्रविद्यथा मुग्धो भुवनान्यदीधयुः स्वर्भानोरध यदिन्द्रमाया अवो दिवो वर्तमाना अवाहन् गूढहं सूर्यं तमसापब्रजेन तुरीयेण ब्रह्मणा बिन्ददत्रिः मामिमं तव सन्तमत्र इरस्यादृग्धोऽभियसानि गारीत् त्वं मित्रोऽसि सत्यराधास्तौ मेहावतं वरुणश्च राजा ग्राब्णो ब्रह्मा युयुजानः सपरियन् कीर्णा देवान्नमसोपशिक्षन् अत्रिः सूर्यस्य दिवि चक्षुराधात् स्वर्भानोरपमाया अधुक्षत् यं वै सूर्यं स्वर्भानुस्तमसा विध्यदासुरः अत्र यस्तमन्वविन्दन्नह्यन्ये अशक्नुवन् एकचत्वारिंशं सूक्तम् विंशत्रिचस्यास्य सूक्तस्य भौमोऽत्र ऋषिः विश्वे देवा देवताः प्रथमादिपञ्चदशर्चामष्टादश्येकोनविंशोश्च त्रिष्टुप् षोडशी सप्तदश्योरतिजगति विंश्याश्चैकपदा विराट्छन्दांसि ॐ को नु वां मित्रा वरुणावृतायं दिवो वामः पार्थिवस्य वा दे ऋतस्य वा सदसित्रासीधां नो यज्ञाय देवा पशुषो न वाजान् ते नो मित्रो वरुणो अर्यमायुरिन्द्र ऋभुक्षा मरुतो जुषन्द नमोभिर्बाये दधते सुवृक्तिम् स्तोमं रुद्राय मीळहुषे सजोषाः आवां येष्ठाश्विनाहुबध्यै बातस्य पद्मन् रथ्यस्य पुष्टौ उत वा दिवो असुराय मन्मा प्रान्धांसि वयज्यवे भरध्वम् प्रसक्षणो दिव्यः कण्वहोता त्रितो दिवः सजोषा भातो अग्निः पूषा भगः प्रभृते विश्वभोज आजिं न जग्मुराश्व श्वतमाः प्रावोरयिं युक्ताश्वं भरध्वम् राय एषेव सेदधीतधीः सुषेव एवैरौषिजस्य होता येव एव मरुतस्तुराणाम् प्रावो वायुं रथयुजं कृणुध्वं प्रदेवं विप्रं पनितारमर्कैः इषुध्यवारितसापः पुरन्धीर्वस्वीर्नो अत्र पत्नीराधिये धुः उप ब एषे वन्द्येभिः शूषैः प्रायौहि दिवश्चितयद्भिरर्कैः उषासानक्ता विदुषीव विश्वमाः वहतो मर्त्याय यज्ञम् अभिवो अर्चे पोष्यावतो नृन्वास्तोस्पतिं त्वष्टारं रराणः धन्या सजोषाधिषण नमोभिर्वनस्पतिं रोषधि राय एषे
तुझे नस्तने पर्वताः सन्तु स्वैतवो ये बसवो न वीराः पनिता आप्त्यो यजतः सदा नो वर्धान्नः शंशं नर्यो अभिष्टौ वृष्णो अस्तोषि भूम्यस्य गर्भं त्रितो नपातमपां सुवृक्ति गृणीते अग्निरेतरी न शूषैः शोचिष्केशो नीरिणाति वना कथामहे रुद्रियाय ब्रवाम कद्राय चिकितुषे भगाय आप ओषधीरुतानो वन्दु द्यौर्वना गिरयो वृक्षकेशाः शृणोतु न ऊर्जां पतिर्गिरः स नभस्तरीयाँ इशिरः परिज्मा शृण्वन्त्वापः पुरो न शुभ्राः परिश्रुचो बब्रिहाणस्याद्रेः विदाचिन्नु महान्तो येव एव ब्रवाम दस्मा वार्यं दधानाः वयश्च न शुभ्वा आवयन्ति क्षुभा मर्तमनुयतम् बधस्नैः आदैव्यानि पार्थिवानि जन्मा पश्चाच्छा सुमखाय वोचम् वर्धन्तां द्यावो गिरश्चन्द्राग्रा उदा वर्धन्तामभिशाता अर्णाः पदे पदे मे जरिमा निधाय बरूत्रेवा शक्राया पायुभिश्च शिशक्तु माता महीरसानः स्मत्सूरिभिर्ऋजुहस्ता ऋजुवनिः कथा दाशेम नमसा सुधानूने वया मरुतो अच्छोक्तौ प्रश्रवसो मरुतो अच्छोक्तौ मानो हिर्बुध्न्यो ऋषे धादस्माकं भूदुपमातिवनिः इति चिन्नु प्रजायै पशुमत्यै देवासो वनते मर्त्यो वा आदेवासो वनते मर्त्यो वः अत्रा शिवां तन्वो धासिमस्या जरां चिन्मे निर्ऋतिर्जग्रसीत तां वो देवा सुमतिर्मूर्जयन्ति मिषमस्याम वसवः शशागोः सानः सुधानुर्मृळयन्ति देवी प्रतिद्रवन्ति सुविताय गम्याः अभिन इळा यूथस्य माता स्मन्नदीभिरुर्वशीवा गृणातु उर्वशीवा बृहद्दिवा गृणानाभ्यूर्ण्वाना प्रभृतस्यायोः शिशक्तु न ऊर्जव्यस्य पुष्टेः द्विचत्वारिंशं सूक्तम् अष्टादशर्चस्यास्य सूक्तस्य भौमोऽत्र ऋषिः प्रथमादिदशर्चां द्वादश्यादिसप्तानां च विश्वे देवाः एकादश्याश्च रुद्रो देवताः प्रथमादिषोडशर्चामष्टादश्याश्च त्रिष्टुप् सप्तदश्याश्चैकपदा विराट् छन्दसि ॐ प्राशं तमाभरुणं दीधिति गीर्मित्रं भगमदितिं नूनमस्याः
स्पृशद्योनिं पञ्चहोता शृणोत्वतूर्थपन्था असुरो मयो भूः प्रतिमे स्तोममदितिर्जगृभ्यात्सूनुं न माता हृदयं सुषेवम् ब्रह्म प्रियं देवहितं यदस्त्यहं मित्रे वरुणे यन्मयो भू उदीरय कवितमं कवीनामुनत्तैनमभि मध्वाघृतेन स नो वसूनि प्रयता हितानि चन्द्राणि देवः सविता सुवति समिन्द्रणो मनसा नेषि गोभिः सं सूरिभिर्हरिवः सं स्वस्ति सं ब्रह्मणा देवहितं यदस्ति सं देवानां सुमत्या यज्ञियानां देवो भगः सवितारायो अंश इन्द्रो वृत्रस्य संजितो धनानां रिभुक्षावाज उतवा पुरन्धिरवन्धु नो अमृतासस्तुरासः मरुत्वतो अप्रतीतस्य जिष्णो रजूर्यतः प्र ब्रवामाकृतानि न ते पूर्वे मघवन्नापरासो न वीर्यं नूतनः कश्चनाप उपस्तु हि प्रथमं रत्नधेयं बृहस्पतिं सनितारं धनानां यः शंसते स्तुवते शम्भविष्ठः पुरूवसुरागमञ्जोहुवानाम् तवोतिभिः स च माना अरिष्टा बृहस्पते मघवानः सुवीराः ये अश्वदा उतवा सन्ति गोदा ये वस्त्रदाः सुभगास्ते शुरायः विसर्माणं कृणुहि वित्तमेषां ये भुञ्जते अपृणन्तो न उक्थैः अपब्रतान् प्रसवे वावृधानान् ब्रह्मद्विषः सूर्याद्यावयस्व य ओहते रक्षसो देववीतावचक्रे विस्तं मरुतो नियात यो वः शमीं शशमानस्य निन्दातुच्छयान् कामान् करते शिश्विदानः तमुष्टु हि यः श्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौमनसाय रुद्रं नमोभिर्देवमसुरं दुवस्य दमूनसो अपसो ये सुहस्ता वृष्णः पत्नीर्नद्यो बिभ्वतष्टाः सरस्वती बृहद्दिवोतराका दशस्यन्तीर्बरिवस्यन्तु शुभ्राः प्रसूमहे सुशरणाय मेधां गिरं भरे नव्यसीं जायमानाम् य आहना दुहितुर्भक्षणासु रूपामिनानो अकृणोदिदं नः प्रसुष्टुतिः स्तनयन्तं रुवन्तमिळस्पतिं जरितर्नूनमश्याः यो अब्धिमाँ उदनिमाँ इयर्ति प्रविद्युता रोदसी उक्षमाणः एष स्तोमो मारुतं शर्धो अच्छ रुद्रस्य सूनूर्युवन्यूं रुदस्याः कामोराये हवते मा स्वस्त्युप स्तुहि पृषदश्वाङ्गयासः
पृथिवीमन्तरिक्षम् वनस्पतिं रोषधीराये अस्याः देवो देवः सुहवो भूतु मह्यं मानो माता पृथिवी दुर्मतौ धात् उरौ देवा अनिवाधे स्याम समश्विनोरवसा नूतनेन मयो भुवा सुप्रणीति गमेम आनोरयिं वहतमोत वीराना विश्वान्यमृता सौभगानि त्रिचत्वारिंशं सूक्तं सप्तदशर्चस्यास्य सूक्तस्य भौमोऽत्र ऋषिः विश्वे देवा देवताः प्रथमादिपञ्चदशर्चां सप्तदश्याश्च त्रिष्टुप् षोडश्याश्चैकपदा विराट् छन्दसि ॐ आधेनवः पयसा तूर्ण्यर्था अमर्धन्तीरुपनोयन्तु मध्वा महोराये बृहतीः सप्त विप्रो मयो भुवो जरिता जोहवीति आ सुष्टुति नमसा वर्तयध्यै द्यावाजाय पृथिवी अमृध्रे पिता माता मधुवचाः सुहस्ता भरे भरे नो यशसावविष्टाम् अध्वर्यवश्चक्रिवां सोमधूनि प्रोवायवे भरत चारुशुक्रम् होतेव नः प्रथमः पाह्यस्य देवमध्वोररिमाते मदाय दशक्षिपो युञ्जते बाहु अद्रिं सोमस्य या शमितारा सुहस्ता मध्वोरसं सुगभस्तिर्गिरिष्ठां च निश्चदद्दुदुहे शुक्रमंशुः असाविते जुजुषाणाय सोमः क्रत्वे दक्षाय बृहते मदाय हरिरथे सुधुरा योगे अर्वागिन्द्र प्रिया कृणुहि हूयमानः आनो महीमरमतिं सजोषा ग्नां देवीं नमसा रातहव्यां मधोर्मदाय बृहतीमृतज्ञामाग्ने वः पथिभिर्देवयानैः अञ्जन्ति यं प्रथयन्तो न विप्रा बपावन्तं नाग्निना तपन्तः पितुर्न पुत्र उपसि प्रेष्ठ आधर्मो अग्निमृतयन्न सादि अच्छामही बृहती शम्तमागीर्दूतो न गन्त्वश्विनाहुबध्यै मयो भुवा सरथायातमर्वाग्गन्तम् निधिं धुरमाणिर्ननाभिं प्रातव्यसो नम उक्तिं तुरस्याहं पूष्णा उत वायोरदिक्षि या राधसा चोदिता रामतीनां या वाजस्या द्रविणोदा उतत्मन् आनामभिर्मरुतो बक्षि विश्वाना रूपेभिर्जातवेदो हुवानः यज्ञं गिरो जरितुः सुष्टुतिं च विश्वे गन्तमरुतो विश्व ऊति आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवं देवी जुजुषाणा घृताचि षग्मां नो वाच मुषति शृणोतु
आबेधसं नीलपृष्ठं बृहन्तं बृहस्पतिं सदने सादयध्वम् सादद्योनिं दम आदिदिवांसं हिरण्यवर्णमरुषं सपेम आधर्षणिर्बृहद्दिवो रराणो विश्वेभिर्गन्त्वोमभिर्हुवानः ग्नावसान ओषधीरमृध्र स्त्रिधातुशृङ्गो वृषभो वयोधाः मातुस्पदे परमे शुक्र आयोर्विपन्यवो रास्पिरासो अग्मन् सुषेभ्यं नमसा रातहव्याः शिशुं मृजन्त्यायवो न वासे बृहद्वयो बृहते तुभ्यमग्ने धियाजुरो मिथुना सह सचन्त देवो देवः सुहवो भूतु मह्यं मानो माता पृथिवी दुर्मतौ धात् उरौ देवा अनिवाधे स्याम समश्विनोरवसा नूतनेन मयो भुवा सुप्रणीति गमेम आनोरयिं वहतमोत वीराना विश्वान्यमृता सौभगानि चतुश्चत्वारिंशं सूक्तम् पञ्चदशर्चस्यास्य सूक्तस्य काश्यपो वत्सारो लिङ्गोक्ताश्च ऋषयः विश्वे देवा देवताः प्रथमादित्रयोदशर्चां जगति चतुर्दशी पञ्चदश्योश्च त्रिष्टुप् छन्दसि ॐ तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतातिं बर्हिषदं स्वर्भिदं प्रतीचीनं वृजनं दोहसे गिराशुं जयन्तमनु यासुवर्धसे श्रिये सुदृशीरुपरस्य याः स्वर्भिरोचमानः ककुभामचोदते सुगोपा असि नादभाय सुक्रतो परो मायाभिरृत आसनामते अत्यं हविः सचते सच्च धातु चारिष्टगातुः सहोता सहोभरिः प्रसस्राणो अनु बर्हिर्वृषा शिशुर्मध्ये युवाजरो विश्रुहाहितः प्राव एते सुयुजो यामन्निष्टये नीचीरमुष्मै यम्यारिता वृधः सुयन्तुभिः सर्वशाशैरभीषुभिः कृभिर्नामानि प्रवणे मुषायति संजर्भुराणस्तरुभिः सुते गृभं वयाकिनं चित्त गर्भासु सुस्वरुः धारवाके सृजुगाथ सोभषे वर्धस्वपत्नीरभि जीवो अध्वरे यादृगेव ददृशे तादृगुच्यते संशायया दधिरे सिद्धयाप्स्वा महीमस्मभ्यमुरुषामुरुज्रयो बृहत्सुवीरमनपच्युतं सह वेत्यग्रुर्जनिवान्वा अतिस्पृधः समर्यता मनसा सूर्यः कविः ध्वंसं रक्षन्तं परिविश्वतो गयमस्माकं शर्म बनवत्स्वा वसुः
Jayam samasya yatunasya ketuna rishisvaram charati yasunamate yadrishmindhaye tamapasyaya vidadya u svayam bahate so aram karat samudramasamavatasthe agrimanarishyadi savanam yasminnayata atranahardikrabanasya rejate yatra matirbidyate putabandhani sahi kshatrasya manasasya chittibhirevavadasya yajatasya sadhrehe avatsarasya sprinavamaranvavihi shavishtham bhajam vidushachidargyam shena asamadithi kakshyo mado vishvavarasya yajatasya mayinaha samanyamanyamarthayantyetave vidurbhishanam paripanamantite sada prino yajato vidvisho badhid bahu vritta shruta vittaryo bahasacha ubhasabara pratyeti bhaticha yadim ganam bhajate suprayabhihi sutam bharo yajamanasya satpatir vishwasa mudha sadhiya mudanchanah bharadhenu rasavachishriye payonu brubano adhyetina swapan yo jagaratamrichah kamayande yo jagaratamusamaniyandi yo jagaratamayam soma ah tavahamasmi sakhyenyoka agnirjagaratamrichah kamayante agnirjagaratamusamaniyandi agnirjagaratamayam soma ah tavahamasmi sakhyenyokah atha chaturtho nuvakah panchachatvarimsham suktam ekadasarjasyasya suktasyatreyah sada prinarishih vishve deva devatah trishtup chandah Om vidadivo vishyannadri muktairayatya ushasho archino guhu apavrita vrijini rutsvargadvi duro manushir deva avaha vi suryo amatim nashriyam sadorvad gavam Mata janati gat dhanvarnaso nadyah khado arnah sthuneva sumita drimhata dyauh asma ukthaya parbatasya garbho mahinam janushe purbhyaya viparbato jihita sadhatadyauravivasanto dasayanta bhuma sukte virbhobacho virdeva jushtairindra nvagni avase hubadhyai ukte virhishma kavayaha suyagya avivasanto maruto yajanti etonvadya sudhyo bhavama praduchuna minabama variyaha
द्वेषांसि सनुतर्दधामायाम प्राञ्चो यजमानमच्छ एताधियं कृणवामा सखायोपयामातां ऋणुता व्रजं गोः ययामनुर्बिशिशिप्रं जिगाय ययावणिङ्वङ्कुरापापुरीशम् अनूनोदत्र हस्तयतो अद्रिरार्चन्येन दशमाशो नवग्वाः ऋतं यदि सर्मागा अविन्दद्विश्वानि सत्याङ्गिराश्चकार विश्वे अस्याभ्युषिमाहिनायाः संयद्गोभिरङ्गिरसो नवन्त उत्स आसां परमे सधस्थ ऋतस्य पथा सर्मा विदद्गाः आसूर्यो यातु सप्ताश्वः क्षेत्रं यदस्योर्बिया दीर्घयाथे रघुश्येनः पतयदन्धो अच्छायुवा कविर्दीदयद्गोषु गच्छन् आसूर्यो अरुहच्छुक्रमर्णो युक्त यद्धरितो वीतपृष्ठाः उद्गानानाबमनयन्त धीरा आशृण्वतीरापो अर्वागतिष्ठन् धियम्बो अप्सु दधिषे स्वर्षाम् ययातरन्दशमासो नवग्वाः अया धिया श्यामदेवगोपा अया धिया तुतुर्यामात्यम्हः षट्चत्वारिंशम् सूक्तम् अष्टर्थस्यास्य सूक्तस्यात्रेयः प्रतिक्षत्र ऋषिः प्रथमादिषड्रिचाम् विश्वे देवाः सप्तम्यष्टम्योश्च देवपत्न्यो देवताः प्रथमर्चस्तृतीयादिपञ्चानां च जगति द्वितीयाष्टम्योश्च त्रिष्टुप् छन्दसि ॐ हयो न विद्वाँ अयुजस्वयं धुरि तां वहामि प्रतरणीमवस्युवम् नास्यावश्मि विमुचं नावृतं पुनर्विद्वान्पथः पुर एतरिजु नेशति अग्न इन्द्र वरुण मित्र देवाः शर्धः प्रायन्त मारुतोत विष्णो उभाना सत्या रुद्रो अधग्नाः पूषा भगः सरस्वती जुषन्त इन्द्राग्निमित्रा वरुणादितिं स्वः पृथिवीं द्यां मरुतः पर्वताँ अपः हुवे विष्णुं पूषणं ब्रह्मणस्पतिं भगं नु शंसं सवितारमूतये उत नो विष्णुरुत बातो अश्रिधो द्रविणोदा उत सोमो मयस्करत उत ऋभव उतराये नो अश्विनोत त्वष्टोत बिभ्वानुमंसते उतत्यन्नो मारुतं शर्ध आ गमद्दिविक्षयं यजतं बर्हिरासदे बृहस्पतिः शर्म पूषोतनो यमद्बरूथ्यं वरुणो मित्रो अर्यमा उतत्येनः पर्वतासः सुषष्टयः सुदीयतो नद्यस्त्रामणे भुवन् भगो विभक्ता शवसावसा गमदुरुभ्य च अदितिः
श्रोतु मे हवम् देवानां पत्नी रुषतीरवन्तु नः प्रावन्तु नस्तु जये वाजसातये याः पार्थिवासो या अपामपिब्रते तानो देवीः सुहवाः शर्म यच्छत उतग्नाभ्यन्तु देवपत्नीरिन्द्राण्यग्नायश्विनी राट् आरोदसी वरुणानि शृणोतु भ्यन्तु देवीर्या ऋतुर्जनीनाम् ओ इति चतुर्थाष्टके द्वितीयोऽध्यायः।